गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पतः नश्चन्वन्नोदिभिस्य साधनगस्वाहा गणाधिपते नमः ओं गणानाः त्वां गणपतिगं हवामहे कविं कवीनामुपमस्त्रवस्तमं ज्येष्ठ